श्री स्वामी समर्थ. जय जय स्वामी समर्थ. पुरुष सूक्तम. हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात्यष्टिष्टदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत् पुरुषः पादस्येह भवत पुनः ततो विश्वङ्व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञात सर्वभूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञात सर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराज्यन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन् परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः हरि ओं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात्यष्टिष्टदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत् पुरुषः पादस्येह भवत पुनः ततो विश्वङ्व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञात सर्वभूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञात सर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराज्यन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः हरि ओं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात्यष्टिष्टदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि
त्रिपादुर्ध्वम् उदेत् पुरुषः पादोस्सेह भवत पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराळ जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञातसर्वहूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः त्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात्यष्टिष्टदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावानस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादुर्ध्वम् उदेत् पुरुषः पादोस्सेह भवत पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराळ जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञातसर्वहूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः स्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात्यष्टिष्टदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावानस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादुर्ध्वम् उदेत् पुरुषः पादोस्सेह भवत पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्माद्विराळ जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः
तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वभूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यानग्रामाश्च ये तस्माद्य ज्ञातसर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः स्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन् परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्त्वात्तिष्ठदशाङ्गुलं पुरुष एवेदं सर्वयदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वङ्व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि दाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वभूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यानग्रामाश्च ये तस्माद्य ज्ञातसर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः स्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन् परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्त्वात्तिष्ठदशाङ्गुलं पुरुष एवेदं सर्वयदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वङ्व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि दाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वभूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यानग्रामाश्च ये तस्माद्य
ज्ञात सर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन् परिधयश्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्त्वात्तिष्ठदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वं व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायत विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वभूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञातसर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन् परिधयश्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्त्वात्तिष्ठदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वं व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायत विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत् पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वभूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञातसर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य
जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः त्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन् परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदं सर्वयदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वङ्व्यक्रामत् शासनानशने अभि तस्माद्विराळ जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यानग्रामाश्च ये तस्माद्य ज्ञातसर्वहूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः स्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन् परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदं सर्वयदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वङ्व्यक्रामत् शासनानशने अभि तस्माद्विराळ जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यानग्रामाश्च ये तस्माद्य ज्ञातसर्वहूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः
यत् पुरुषं व्यदधुहा कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वं व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षणपुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञातसर्वहूतः ऋचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुहा कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्यः सन्ति देवः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावाणस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वं व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षणपुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञातसर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञातसर्वहूतः ऋचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुहा कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च
प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिश्नोर्द्योहा समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावानस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वं व्यक्रामत् शासनान् शने अभि तस्माद्विराजायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञात सर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञात सर्वहूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिश्नोर्द्योहा समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावानस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वं व्यक्रामत् शासनान् शने अभि तस्माद्विराजायतो विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञात सर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञात सर्वहूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिश्नोर्द्योहा समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त
देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। हरि ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्त्वात्तिष्ठदशाङ्गुलं पुरुष एवेदं सर्व यदद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणो यद्दण्डेनातिरोहति एतावानस्य महिमा तोज्जायाष्टं पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वम् उदेत्पुरुषः पादस्येह भवत पुनः ततो विश्वं व्यक्रामत् शासनान् शने अभि तस्माद्विराज जायत विराजो अधिपुरुषः स जातो यत्यरिचत् पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो यस्यासि उदाज्यं ग्रीष्म इद्मः शरद्धविः तं यज्ञं बहिर्षि प्रोक्षण पुरुषं जातमग्रतः तेन देव अयजन्त साध्या ऋषयश्च ये तस्मात् ज्ञात सर्वहूतः संवृतं पुरुषदाज्यं पशुन्ताश्चक्रे वायव्या नारण्यान् ग्रामाश्च ये तस्माद्य ज्ञात सर्वहूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्य जुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावोः जज्ञिरे तस्माज्जाता अजावयः यत् पुरुषं व्यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु का उरुपादा उच्यते ब्राह्मण्यस्य मुखमासीद बाहुराजन्यः कृतः उरु तदस्य यदवैश्यः पदभ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखान्तिश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्या आसीदन्तरिक्षं शिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन परिधय श्रीः सप्तः समिधः कृतः देवा यद्यज्ञं तण्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। फलश्रुति विष्णुसूक्त हरि ओं अतो देवा अवन्तूर्णो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रिधानि दधे पदं समूढमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् विष्णुः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सुखा तद विष्णुः परं पदं सदा पश्यन्ति सूरयः दिविवत चक्षुरा ततं तद्विप्रासो विपण्यव्यो जाग्रो वासं समिन्दते विष्णोर्यत परं पदं। श्री स्वामी समर्थ। ओम नमो भगवते वासुदेवाय नमः।